व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैर्निशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। प्रथमा निर्दिष्टं समास उपसर्जनम् इति सूत्रस्य व्याख्यानं साम्प्रतं प्रचलति। तत्र यद्व्याख्यानं पूर्वदिने सञ्जातं यत्र उभयनिर्दिष्टस्य स्थितिः वर्तते तत्र कस्य उपसर्जनसंज्ञा भविष्यति। यथा राज्ञः कुमारीं श्रितः इत्यत्र अत्र राज्ञः इति षष्ठ्यन्तं पदं कुमारी इति द्वितीयान्तं पदं। राज्ञः कुमारी इत्यत्र षष्ठी समासे षष्ठी सूत्रेण अत्र समासः भवति इति कृत्वा राज्ञः इत्यस्य उपसर्जनसंज्ञा प्राप्नोति। कुमारीं श्रितः इत्यत्र द्वितीयान्तं पदं कुमारी इति तत्रापि उपसर्जनसंज्ञा प्राप्नोति। तर्हि राज्ञः कुमारीं श्रितः इति वाक्ये राज्ञः राजशब्दस्यापि पूर्वनिपातापत्तिः कुमारी शब्दस्य पूर्वनिपातापत्तिः स्यात्। तदर्थम् एतत् समाधानं दत्तं यत् तत्र सम्बन्धात् एतत् गन्तव्यं यं प्रति यत् अप्रधानं तं प्रति तत् उपसर्जनसंज्ञं भवति। कुमारीं प्रति अप्रधानं भवति राज्ञः, श्रितः प्रति अप्रधानं भवति कुमारी। फलतः षष्ठी समासे राज्ञः इत्यस्य उपसर्गसंज्ञा, द्वितीया समासे तत्र कुमारी इत्यस्य उपसर्गसंज्ञा पृथक्तया भवति। एवं रूपेण पूर्वदिने एतत् समाधानं तत्र सम्यक्तया प्रदत्तमासीत्। किन्तु एवं भूतं किंचित् स्थलं यत्र षष्ठ्यन्तं पदद्वयं भवेत् समासे, तत्र कस्य षष्ठ्यन्तस्य पूर्वनिपातः स्यात्। भाष्यकारः आक्षेपम् इमं प्रस्तौति। अथ यत्र द्वे षष्ठ्यन्ते तस्मात् तत्र प्रधानस्य उपसर्गसंज्ञा न भवति। राज्ञः पुरुषस्य पुस्तकम् इति वाक्यं स्वीकरोतु। तत्र राज्ञः इत्यपि षष्ठ्यन्तं पदं, पुरुषस्य इत्यपि षष्ठ्यन्तं पदम्। अत्र उपसर्जनसंज्ञा राज्ञः वा भवतु पुरुषस्य वा भवतु इति प्रश्नः भवति। अत्र राज्ञः इति विशेषणम् अप्रधानं वा पुरुषस्य इति प्रधानम्। अत्र षष्ठ्यन्तं पदं तत्र राज्ञः इत्यपि वर्तते, पुरुषस्य इत्यपि विद्यते। अत्र उपसर्जनसंज्ञा उभयोः स्यात्, रिकस्य पूर्वनिपातः स्यात् इति तत्र प्रश्नः। एतस्य विषये समाधानं भवति षष्ठ्यन्तयोश्च उपसर्जनत्वे उक्तम्। यत्र षष्ठ्यन्तस्य षष्ठ्यन्तयोः समासः भवति, तत्र अर्थाभेदात् प्रधानस्य अपूर्वनिपातः
किं तात्पर्यम् एतस्य? अत्र उभयत्र षष्ठ्यन्तं पदम्। तो यत्र राज्ञः पुरुषस्य इत्यादौ राज्ञः इत्यपि षष्ठ्यन्तं पदं पुरुषस्य इत्यपि षष्ठ्यन्तं पदम् उभयोः समासे अत्र अर्थस्य अभेदः। अर्थस्य अभेदः कथम्? यतो हि तत्र षष्ठ्या तत्र सम्बन्धः उच्यते। सम्बन्धस्य दुष्टः भवति। एकः सम्बन्धस्य प्रतियोगी अन्यश्च अनियोगी भवति। यः अनियोगी सः प्रधानत्वेन स्वीक्रियते, यश्च प्रतियोगी स अप्रधानत्वेन स्वीक्रियते। अत्र यदा उभयत्र उभयेपि पदे षष्ठ्यन्ते वर्तेते तर्हि स्वं स्वं अनुयोगिनं प्रति उभेपि अप्रधाने पदे वर्तेते। तद्रीत्या अर्थाभेदः। किन्तु यं प्रति यस्य अप्रधानत्वं प्रधानत्वं वा वर्तते तद्दृष्ट्या यं प्रति यत् अप्रधानं तं प्रति तत् उपसर्जनं भवति। यथा अत्र राज्ञः पुरुषस्य पुस्तकम् इत्यादौ अत्र स्वस्वामिभावसम्बन्धात्रापि वर्तते, पुरुषस्य पुस्तकम् इत्यत्रापि स्वस्वामिभावसम्बन्धः। तस्य सम्बन्धस्य प्रतियोगी भवति राज्ञः इति पदम्, अतः स तत्पदम् अप्रधानं। तस्य उपसर्जनसंज्ञा भवति प्रथमादिशमास उपसर्जनम् इति सूत्रेण तस्यैव च पूर्वनिपातः भवति। अतएव प्रधानस्य पूर्वनिपातः न भवति। उपसर्जन इति या संज्ञा सा यथा पूर्वमुक्तम् आसीत् तत्र अन्वर्थकी अपि वर्तते। विसृज्यते विशेषणं भवति यत् तत् उपसर्जनं तद्दृष्ट्यापि अत्र उपसर्जनं राज्ञः इति पदं भवति, न तु पुरुषस्य इति पदम्। अतः अत्र राजन् इति शब्द राज्ञः इति शब्दस्य पूर्वनिपातः भविष्यति, तेन राजपुरुषस्य इति स्यात्। पुरुषस्य इति तु पुस्तकम् इति पदं प्रति अर्थं प्रति वा तस्य अप्राधान्यं वर्तते पुरुषस्य इति, न तु राज्ञः प्रति तस्य पुरुषस्य अप्राधान्यं वर्तते। अतः प्रधानस्य पुरुषस्य तत्र पूर्वनिपातः न भवति, तस्य च तत्र उपसर्जनसंज्ञापनं भवति। एवं न चेत अकृतं भवति उपसर्जनं पूर्वम्। अर्थात् अत्र उपसर्जनं पूर्वम् इत्यस्य प्रवृत्तिः प्रधाने विषये न भवति। चेदुच्यते स्वं स्वं अनियोगिनं प्रति उभयोः प्रतियोगित्वात् अत्र अभेदत्वं यद्यपि विद्यते, किन्तु तथापि तत्र राज्ञः प्रति तस्य अनियोगित्वमेव न तु प्रतियोगित्वम्। अतः अनियोगित्वात् तस्य प्राधान्यं भवति। अतः अर्थश्चाभिन्नः इति कृत्वा प्रधानस्य पूर्वनिपातः न भविष्यति इत्युक्तम्। यतो हि तत्र उपसर्जनत्वं तस्य तं प्रति तस्य उपसर्जनत्वं नास्ति, राज्ञः प्रति उपसर्जनं नास्ति। पुस्तकं प्रति भवतु उपसर्जनत्वं, किन्तु राज्ञः प्रति उपसर्जनं नास्ति। अतः राज्ञः पुरुषस्य इत्यत्र
राज्ञः इत्यस्यैव निपातसंज्ञा पूर्वनिपातश्च भविष्यति। उत्सर्जनसंज्ञा पूर्वनिपातश्च भवति इत्यर्थः स्वीकरणीयः। अत्रापि कश्चन आक्षेपः भगवता भाष्यकारेण दत्तः, भवतु एतत् समाधानम्, किन्तु अन्यः कश्चन दोषः अत्र आयाति। अत्र भाष्यकारः वदति यद्यपि तावत् एतत् उत्सर्जन कार्यं परिहृतम्, अर्थात यह प्रतियोगी स एव उत्सर्जन संख्या भवति विशेषणत्वात् उत्सर्जनत्वात् तस्य पूर्णिपातः इति तु जातम्। इदम् अपरं प्राप्नोति, अर्थात इदं तत्र दोष विशेषः अयम् आयाति राज्ञः कुमार्याः। अत्र राज्ञः कुमार्याः इत्यत्र समासः उभय, तत्र उभेपि षष्ठ्यन्ते पदे। अत्र पूर्व विवेचनानुसारेण राज्ञः इत्यस्य उत्सर्जन संज्ञायाः सत्त्वात् पूर्वनिपातः भवति, किन्तु कुमारी इत्यस्य उत्सर्जन संज्ञा अस्त्येव। तद्दृष्ट्या तर्हि अस्य गोस्त्रीरुपसर्जनस्य इति सूत्रेण तत्र ह्रस्वः प्राप्नोति। कुमारी इति स्यात्, न तु राजकुमारी इति। एतस्य दोषस्य निवारणं कथं विचारः उक्तं वा? वार्तिककारः कथयति अत्र उक्तं वर्तते, समाधानं पूर्वं कथितमस्ति। कथं किम् उक्तं, क्व च उक्तमस्ति? भाष्यकारः समाधाति परवल्लिङ्गं द्वन्द्व तत्पुरुषौ इति सूत्रे एतस्य समाधानं दत्तं भवति। परवल्लिङ्गमिति शब्दार्थौ इति, तत्र परवल्लिङ्गं भवति शब्दार्थः, शब्दः शब्दार्थस्य, शब्दश्च शब्दार्थः, शब्दार्थः। परवल्लिङ्गं पर्वत लिंगम भवति। कुत्र ह्रस्वः भवति, कुत्र ह्रस्वः न भवति। अत्र तु उत्सर्जन संज्ञा वर्तते, ततः ह्रस्वः स्यात्। तदा उच्यते यत्र औपदेशिकः स्त्रीलिंगः शब्दः भवति तस्य ह्रस्वः भवति, तत्र औपदेशिकस्य ह्रस्वत्वम्। तो राज्ञः कुमारी राजकुमारी इत्यत्र किम औपदेशिकः स्त्रीलिंगः शब्दः कुमारी इति न भवति वा? तदा उच्यते न। कथं? यतोहि राज्ञः कुमारी राजकुमारी इति यदा समासः भवति ततः एतस्य समस्तस्य किं लिंगं स्यात् इति प्रश्ने सूत्रम् आयाति परवल्लिंगं द्वन्द्व तत्पुरुषयोः। तो पर्वत लिंगम अत्र वतिकरणं वर्तते। वतिकरणेन कुमारी शब्दनिष्ठस्य स्त्रीत्वस्य अतिदेशः भवति राजकुमारी इति समस्ते पदे। तेन राजकुमारी इति शब्दः यत् स्त्रीलिंगः भवति तत्र स्त्रीलिंगत्वम् आतिदेशिकं वर्तते। अर्थात परवल्लिंगम द्वन्द्व तत्पुरुषयोः इति सूत्रेण तत्र स्त्रीलिंगत्वस्य अतिदेशः भवति, आरोपः भवति, न च औपदेशिकः स्त्रीलिंगः राजकुमारी शब्दः। फलतः अत्र गोस्त्रीरूपसर्जनस्य इति सूत्रस्य तत्र प्रवृत्तिरेव न भवति इति एतत्समाधानं भगवता भाष्यकारेण अत्र कृतं वर्तते। प्रथमादृष्टं समास उत्सर्जनम् इत्येवं रूपेण एतस्य सूत्रस्य व्याख्यानं संजातम्। अत्र यत् समाधानं प्रधानतया आगतं यत्र उभेपि पदे द्वितीयान्तत्वेन तृतीयान्तत्वेन चतुर्थ्यन्तत्वेन पञ्चम्यन्तत्वेन षष्ठ्यन्तत्वेन सप्तम्यन्तत्वे वा निर्दिष्टे स्यातां तत्रापि यं प्रति यस्य अप्राधान्यं
तस्यैव उपसर्जन संज्ञा भवति उपसृज्यते विशेषणी भवति यत् तत् उपसर्जनम् इति तत्र रीत्या न तु प्रधानस्य उपसर्जन संज्ञा भवति अतः प्रधानस्य पूर्वनिपातः भवति सम्यक्तया समाधानं भगवता भाष्यकारेण उपस्थापितम्। अन्यत् सूत्रम् आयाति एक विभक्ति चा पूर्व निपाते। अत्र विचारः भवति यत्र उपसर्जन संज्ञा बोधकं सूत्रं प्रथमानिष्टं समास उपसर्जनम् इति पूर्वम् आयातम्। पुनः एक विभक्ति चा पूर्व निपाते इति सूत्रं किमर्थम् उक्तं वर्तते, का आवश्यकता वर्तते पुनः उपसर्जन संज्ञा विधानस्य एकेनैव उभयत्र कार्यं स्यात् इति धिया अयम् आक्षेपः भवति भाष्यकारस्य। द्वितीयादीनामपि अनेन उपसर्जन संज्ञा प्राप्नोति तत्र को दोषः तत्र अपूर्वनिपातः इति प्रतिषेधः प्रसज्यते। प्रश्नः अयम् आगतः यत् प्रथमादृष्टं समासर्जनम् इति सूत्रं मास्तु एवं चा पूर्वनिपाते इत्येव सूत्रमस्ति। अनेन उपसर्जन संज्ञा द्वितीयादीनां समेषां स्यात् किमर्थम् इदं तत्र पूर्वं सूत्रं कथितं वर्तते इति प्रश्नः। यतो हि सूत्रद्वयं तु भगवता भाष्यकारेण उपदिष्टमेव, तर्हि इत्थं चेत् स्वीक्रियते यथा आक्षेपः भवति तत्र कः दोषः आयाति। भाष्यकारः समाधाति तत्रैव तत्र अपूर्वनिपातः इति प्रतिषेधः प्रसज्यते। उपसर्जन संज्ञा तु स्यात् किन्तु उपसर्जनं पूर्वम् इति सूत्रेण अनेन सूत्रेण कृता या उपसर्जन संज्ञा तस्य उपसर्जन संज्ञा कस्य उत्सर्जनं पूर्वम् इति सूत्रेण पूर्वनिपातः न भवितुमर्हति। कथं तत्र अस्मिन्नेव सूत्रे यद् वाक्यम् अपूर्वनिपाते अर्थात् अनेन सूत्रेण यस्य उपसर्जन संज्ञा भवति तस्य पूर्वनिपातः न भवति, तो तत्र अपूर्वनिपातः इति प्रतिषेधः प्रसज्येत। एवं तत्र विचारः कृतः वर्तते। अत्र पुनः अपि भाष्यकार तत्र वार्तिककारः वार्तिकं वदति नाप्रतिषेधात्। अत्र यत् अत्र अपूर्वनिपातः इत्यत्र यः न वर्तते सः कस्मिन् अर्थे वर्तते इति पूर्वम् एतस्य निर्णयः करणीयः। तत्र विग्रहे यन्नियत विभक्तिकं तस्य उपसर्जन संज्ञा स्यात् न तस्य पूर्वनिपातः इति सूत्रार्थः कौमुद्यां वर्तते। अपूर्वनिपातः इत्यत्र यः न वर्तते सः कस्मिन् अर्थे वर्तते अर्थात् पर्युदासे अर्थे वर्तते प्रसज्य प्रतिषेधे अर्थे वा वर्तते। भाष्यकार अत्र समादधाति नायं प्रसज्य प्रतिषेधः। यदा प्रसज्य प्रतिषेधः नास्ति तर्हि अत्र एतस्य किं कः अर्थः स्यात्। यतो हि यः सूत्रार्थः कौमुद्यादि ग्रंथे वर्तते तो न तो तस्य पूर्वनिपातः अनेन अर्थेन तत्र प्रसज्य प्रतिषेधः सूच्यते। अन्यथा तु अपूर्वनिपातः इत्यस्य भिन्नः अर्थः स्यात्। तत्र प्रसज्य प्रतिषेधः नास्ति इति भाष्यकारः वदति। पूर्वनिपाते नो अर्थात पूर्व निपात विषये तस्य उपसर्ग संज्ञा न भवति। पूर्व निपात भिन्न विषये निपात संज्ञा भवति।
विग्रहे अन्य नियत विभक्तिकम अपूर्व निपात भिन्न स्थले पूर्व निपात भिन्न स्थले तस्य उपसर्ग संज्ञा भवति इति यदा पर्युदासार्थकः न गृह्यते तदा अयम् अर्थः स्यात्। यदा प्रसज्य प्रतिषेधः विग्रहे अन्यत विभक्तिकम तत् उत्सर्जनम संज्ञम भवति पूर्व निपात विषये न भवति। पूर्व निपाते इत्यत्र निपाते विषय सप्तमी सह एव अर्थात्र भगवता भाष्यकारेण विचार्यते नायं प्रसज्य प्रतिषेधा पूर्व निपाते नो इति किं तर्हि पर्युदासो अत्र न पर्युदासार्थे वर्तते यद अन्यत् पूर्व निपातात् इति विग्रहे यन्नियत विभक्तिकम पूर्व निपातात् यत् अन्यत् तस्य उपसर्जन संज्ञा भवति इति सूत्रार्थस्य। अर्थात पूर्व निपाते अव्यापारः पूर्व निपात विषये अस्य व्यापारः नास्ति। यदि केनचित् प्राप्नोति तेन भविष्यति अर्थात केनापि भिन्नेन सूत्रेण यदा प्राप्नोति तस्मिन् विषये भवितुमर्हति। पूर्वेण च प्राप्नोति पूर्वेण अर्थात प्रथमानिष्टं समास उत्सर्जनम् इति सूत्रेण यत् उपसर्ग संज्ञकं भवति तस्य पूर्वनिपातः भवति। किन्तु पूर्वनिपात भिन्न विषये एव अनेन सूत्रेण उपसर्जन संज्ञा विधीयते। अतः तस्मिन् विषये तस्य सूत्रस्य प्रवृत्तिर्न भवति। अतएव पर्युदासः अर्थः स्वीकरणीयः न तु प्रसज्य प्रतिषेधः। अपरमपि समाधानं वार्तिककारः कथयति अप्राप्तेर्वा अथवा तत्र एतस्य उपसर्जन संज्ञकस्य पूर्वनिपातस्य प्राप्तिरेव नास्ति। कथम् अनन्तरा या प्राप्ति सा प्रतिषिध्यते अनन्तरा या प्राप्ति सा प्रतिषिध्यते। अत्र उपसर्जन संज्ञा विधायकं सूत्रद्वयम् प्रथमं प्रथमानिष्टं समास उपसर्जनमिति द्वितीयम् एक भक्ति चा पूर्वनिपाते। अत्र अनन्तरस्य विधिर्भाव प्रतिषेधो भवति इति रीत्या तत्र अनन्तरः विधिः कः वर्तते एक व्यक्ति चा पूर्वनिपाते। प्रथमः विधिः कः वर्तते प्रथमानिष्टं समाससृजनम् इति सूत्रेण विहितः यः उपसर्जन संज्ञा विधिः सः वर्तते। अतः प्रतिषेधः कस्य विधेः स्यात् अनन्तरस्य विधेः। अतः अनन्तरस्य विधेः पूर्वनिपात विषये प्रतिषेधः भवति अपूर्वनिपातः इत्यनेन। अतएव भाष्यकारः समाददाति अनन्तरस्य विधिर्वा प्रतिषेधो वा इति पूर्वा प्राप्तिः अप्रतिषिद्धा तया भविष्यति। पूर्वा प्राप्तिः अर्थात प्रथमानिष्टं समासोच्चन सूत्रेण या उपसर्ग संज्ञा विधीयते तस्य उपसर्ग संज्ञा कस्य पूर्वनिपातः उपसर्जनं पूर्वमिति सूत्रेण भवति। एक व्यक्ति चा पूर्वनिपाते इति सूत्रेण यस्य उपसर्ग संज्ञा भवति तस्य प्रतिषेधः भवति तस्य पूर्वनिपातः न भवति। अत्र एवमपि वक्तुं शक्यते न च इयं प्राप्तिः पूर्वां प्राप्ति बाधते। अर्थात प्रथमानिष्टं समासोत्सर्जनम् इति सूत्रं प्रबाद्य एक व्यक्ति चा पूर्वनिपात इति सूत्रेण निपात संज्ञा भवतु पूर्व प्राप्तेः बाधा स्यात् ननु चेयं प्राप्तिः पूर्वां प्राप्तिं बाधते। समाधानं वदति भाष्यकारः नोत्सहते प्रतिषिद्धः सति बाधितो यस्य प्रतिषेधः स्वयमेव भवति सा तत्र अन्यां प्राप्तिं बाधितुं नार्हति।
नोत्सहते प्रतिषिद्धा सती बाधितुम। बाधितुम माने अन्याम प्राप्तिम बाधितुम इयम प्रतिषिद्धा प्राप्ति बाधितुम नोत्सहते इत्यर्थः। अनन्तरं तत्र वार्तिकं वर्तते एक विभक्तावष्ठ्यन्तवचनम्। एक विभक्तावष्ठ्यन्तानाम् इति वक्तव्यम्। किं तात्पर्यम् एतस्य? एक विभक्तौ अर्थात विग्रह या नियत, एक विभक्तो नाम विग्रह या नियत विभक्ति। तत्र एक विभक्तौ एक विभक्ति अर्थात नियत विभक्ति विषये तत्र षष्ठ्यन्तानां विषये एतद् वक्तव्यम्। यत्र षष्ठ्यन्तं भवति तत्र एतस्य प्रवृत्तिर्न भवति। यथा अर्धं पिप्पल्याः इति अर्धपिप्पली। अत्र पिप्पल्याः इति षष्ठ्यन्तं पदम्, तस्य विषये एतत् सूत्रं न प्रवर्तते इति प्रश्नः, आक्षेपो वा। तद्विषये तत्र वार्तिकं भाष्यं च भवति। उक्तं वा, किमुक्तम्? अर्थात् एतस्य अर्धं पिप्पल्याः इत्यस्य तात्पर्यं यद् वर्तते, यत् अर्धं पिप्पल्याः इत्युक्ते पिप्पली इत्यस्यापि एक विभक्ति चापूर्व निपाते इति सूत्रेण उपसर्जन संज्ञा स्यात्। गोस्त्रोरुपसर्जनस्य सूत्रेण अत्र ह्रस्वः स्यात्। अर्ध पिप्पल इति रूपं स्यात्, अर्ध पिप्पली इति रूपं स्यात् इति प्रश्नस्य आशयः। भाष्यकारः अत्र समाधाति उक्तं वा, कुत्र उक्तं? परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इति सूत्रे उक्तं। किं परवल्लिङ्गम् इति शब्दार्थौ, परवल्लिङ्गम् इति शब्दार्थौ। तात्पर्यं किं? शब्दार्थौ अर्थात् शब्दार्थौ औपदेशिकौ ग्राह्यौ, न तु आतिदेशिकौ। अत्र अर्धपिप्पली यः शब्दः भवति, तत्र पिप्पली इत्यत्र यत् स्त्रीत्वं तत्र औपदेशिकं नास्ति। यथा राजकुमारी विषये उक्तम् आसीत्, अत्रापि परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इति सूत्रेण परवल्लिङ्गता अतिदिष्टा वर्तते। फलतः अत्र ह्रस्वस्य प्राप्तिर्न स्यात्, अपितु अर्धपिप्पली इत्येव स्वरूपं स्यात्। तेव उच्यते तत्र औपदेशिकस्य ह्रस्वत्वम् आतिदेशिकस्य श्रवणं भविष्यति। अत्र औपदेशिकं नास्ति, आदेशिकस्य श्रवणं भविष्यति इत्यर्थः किं तात्पर्यम्? आतिदेशिकस्य यथा स्वरूपं तथा स्वरूपस्य श्रवणं भविष्यति। अर्थात् अर्धपिप्पली इति अह्रस्वान्तम् एव स्वरूपं तस्य स्यात्। पुनः प्रश्नः भवति, एक विभक्ति चापूर्व निपाते इति यत् अपरं सूत्र निपात संज्ञा बोधकम् उपदिष्टं वर्तते, एतस्य सूत्रस्य कानि प्रयोजनानि भवितुमर्हन्ति? कानि पुनः अस्य योगस्य प्रयोजनानि? तत्र वार्तिकं भवति प्रयोजनं द्विगुप्राप्तापन्नानां पूर्वोपसर्गाः। अत्र द्विगुसमासे विषये एतस्य सूत्रस्य प्राप्तिः पंचभिर्गोभिः क्रीतः पंचगुः दशगुः। अत्र द्विगुसमासः, द्विगुसमास विषये एतस्य सूत्रस्य प्राप्तिर्भवति। अत्र गो शब्दस्य एक विभक्ति चापूर्व निपाते तेन उपसर्जन संज्ञा, गोस्त्रोरुपसर्जन इति सूत्रेण ह्रस्वः। एवमेव प्राप्तापन्न इत्यादि सूत्र विषये यथा अत्र प्राप्तो जीविकाम् इति प्राप्त जीविका
प्राप्तो जीविकाम् अत्र प्राप्त शब्देन जीविका प्राप्त शब्द से जीविका शब्देन अत्र समासः अत्र अतः अत्रापि एतस्य सूत्रस्य प्रवृत्ति अर्थात उत्सर्जन संज्ञा विधायकस्य एतस्य विवक्षिता पूर्वनिपातित सूत्रस्य अत्र प्रवृत्तिर्भवति यतो हि अत्र समास विधायकं यत् सूत्रं वर्तते तत्र समास शास्त्रे प्रथमादिष्टं प्राप्त शब्दः आपन्न शब्दः वर्तते फलतः अत्र प्राप्त शब्दस्य पूर्वनिपातः भवति अनन्तरम् अतएव प्राप्त जीविका अत्र जीविका शब्दः अत्र विग्रहे नियति व्यक्तिकः अतः अनेन सूत्रेण तस्य निपात संज्ञा भवति किंतु तस्य पूर्व निपातः न भवति एवं रूपेण समाधानम् अत्र दत्तं वर्तते एवमेव आपन्नो जीविकाम् इति आपन्न जीविका अलम पूर्वः यः समासः अलम कुमार्यै इति अलम कुमारी अत्रापि कुमारी शब्दस्य अलम पूर्वः अयं समासः अत्रापि कुमारी शब्दस्य उत्सर्जन संज्ञा तस्य ह्रस्वः तत्र ह्रस्वत्वं भवति एवमेव उपसर्गाः उपसर्ग विषयः उपसर्गाः क्तार्थे उपसर्गाः यत्र क्तार्थे वर्तन्ते यत्र निष्क्रान्ताः कौशम्ब्याः इति निष्कौशाम्बिः निर्गतः वाराणस्याः इति निर्वाराणसी अत्र उपसर्गाः क्तार्थे यत्र सन्ति तत्र समासः भवति अत्र निष्कौशाम्बिः निर्वाराणसी इत्यत्रापि कौशाम्बी शब्दः वाराणसी शब्दः यः वर्तते तस्य उपसर्ग संज्ञा भवति अनन्तरं च अत्र तत्र अनेन ह्रस्वः भवति गोस्त्रोत्सर्गे ह्रस्वः भवति अलम कुमारी इत्यत्र पर्यादयो ज्ञलानाद्यर्थे चतुर्थ्या इति तत्र वार्तिकेन अत्र समासः भवति एवं भूतः विचारः तत्र संजातः एकवति चापूर्णिपाते सूत्रेण भाष्यकारेण अत्र भूयान् शोभनश्च विचारः यद्यपि सर्वोपि विचारः भगवतः भाष्यकारस्य शोभनमेव भवति किन्तु येषु विषये अस्माकं बुद्धेः प्रवेशः सम्यक्तया वयं तस्य ज्ञाने समर्थाः भवामः तद्विषये जानीमः यत्र बुद्धिः न प्रसरति न वा स्पृशति तस्मिन् विषये तत्तु ज्ञानमेव भवति गंभीरं स्वरूपं वर्तते भाष्यकारस्य भाष्यस्य च अतः तत्र यथाशक्त्या प्रयत्नं यथाशक्ति प्रयत्नं विधीयते अनन्तरं सूत्रं भवति अर्थवदधातुरप्रत्ययः प्रातिपदिकम् प्रसिद्धम् एतत् सूत्रं भूयान् विचारः एतस्मिन् सूत्रे भाष्ये अन्यत्रापि वर्तते अत्र अर्थशब्दः अविधेयवाचकः वर्तते वक्ति च तथा काशिकाकारः अविधेयवचनः अर्थशब्दः अर्थवशब्दस्वरूपं प्रातिपदिकसंज्ञं भवति धातु प्रत्ययो वर्जयित्वा एवं रूपेण तत्र काशिकाकारेण एतस्य अर्थः उक्तः प्रयोगस्य डित्थः कपित्थः कुण्डं पीठम् इत्यादि प्रयोगाः तत्र दत्ताः सन्ति सिद्धान्तकौमुद्यां तु भगवता भट्टोजी दीक्षितेन तत्तु भिन्नमेव अर्थं कृतं वर्तते
धातुं प्रत्ययं प्रत्यांतं च वर्जित्वा अर्थवत् शब्दस्वरूपो प्रातिपदिक संज्ञं स्यात्। अत्र अर्थः अस्ति इति अर्थवान् अत्र यतोहि अत्र शब्दस्वरूपम् इति विशेष्यं वर्तते अर्थवत्, अतएव नपुंसकलिङ्गं तत्र अर्थवदिक पदं वर्तते। असन्निहिते विद्यमानत्वात् अत इनि ठनौ इति यत्र इनि प्रत्ययः न भवति अतु प्रत्ययः भवति इति सर्वं विदितमेव। अत्र भगवता भाष्यकारेण किं विचारितं तस्मिन् विषये उच्यते। अन्ये ये विचाराः ते प्रौढमनोरमायां शेखरे च प्रसिद्धाः सन्ति, तस्मिन् विषये अधुना नैव उच्यते। प्रश्नः भवति अर्थवत् ग्रहणं किमर्थम्? अर्थवदिति व्यपदेशाय उत्तरं वर्तते। अर्थवतः एव ग्रहणाय व्यवहाराय, व्यपदेशाय व्यवहाराय, व्यवहारः अपदिश्यते इति अपदेशः, विशिष्टः अपदेशः व्यपदेशः, मुख्यः व्यवहारः। अर्थविति व्यपदेशाय मुख्य व्यवहाराय वर्णानां मा भूति। अत्र प्रश्नः भवति यत् वर्णानां मा भूति इति कथनं किमर्थं वर्तते? वर्णानाम् इत्यस्य किं तात्पर्यम्? यद्यपि एकाक्षरकोशे अक्षराणां पृथक् पृथक् कश्चन अर्थः तत् निर्दिष्टः वर्तते, तद्दृष्ट्या वर्णोऽपि अर्थवान् भवति। तदा वर्णानां मा भूति इति कथनं तु भगवता भाष्यकारस्य तत्र उचितं न भवेत्। वर्णानां मा भूति इति इत्यस्य किं तात्पर्यम्? वर्णानाम् इत्यत्र पदघटकवर्णानां, यतोहि पदं सम्पूर्णं पदम् अर्थवत् भवति, तद्घटकवर्णः अनर्थकः भवति, तेषां कश्चन अर्थः न भवति इति तात्पर्यम्। अन्यथा ओ इति अकारः वासुदेवः, को इति को इत्यस्य जलम् इत्यर्थोऽपि भवति, ब्रह्म इत्यर्थोऽपि भवति। एवं वर्णानाम् अर्थात् पदघटकवर्णानां न भवेत् इति कृत्वा वर्णानां मा भूति इत्यस्य तात्पर्यम्। किञ्च स्यात् इति प्रश्नः भवति। उत्तरं भवति धनं वनम् इति न लोपः प्रातिपदिकान्तस्य न लोपः प्रसज्येत्। अत्र किञ्च स्यात् इति यः प्रश्नः धनं वनम् इति न लोपः प्रातिपदिकान्तस्य इति न लोपः प्रसज्येत् इति उत्तरम्। अनेन उत्तरेणैव ज्ञायते पृथक्तया अर्थबोधकतया प्रसिद्धः यः वर्णः सः वर्णः अत्र न गृह्यते, अपितु धनं वनम् इत्यादि पदेषु पदघटकः यः वर्णः तेषामेव पदघटकानां वर्णानाम् अत्र वर्णानां मा भूत् इत्यत्र वर्णपदेन ग्रहणम् इति तात्पर्यम्। धनं वनम् इत्यत्र यदा प्रत्येकं वन इति पदस्य, धन इति पदस्य घटकानि यानि घटकाः ये वर्णाः व इति न इति ध इति न इति एतेषामपि प्रातिपदिक संज्ञा स्यात् अर्थवत् इति पदा तत्र विशेषणाभावात् फलतः न लोपः प्रातिपदिकान्तस्य इति सूत्रेण तस्य नकारस्य लोपः स्यात्।
अत्रापि प्रश्नः कश्चन भवितुमर्हति। अत्र यः नकारः चेत् तस्य प्रातिपदिकसंज्ञा क्रियते तर्हि प्रातिपदिकं तु भवति, प्रातिपदिकान्तं कथं स्यात्? यतोहि अन्तशब्दः अवयवपरः, कस्य समुदायस्यैव अवयवः भवति, अतः प्रातिपदिकसंज्ञां तदन्तस्य इति तत्र तदन्तत्वं कथं नकारे आगच्छेत्? तदा उच्यते व्यपिदेशवद्भावेन। विदेशोद्भावेन अत्र नकारः अन्त्यः भवति, तस्य लोपस्य प्राप्तिः स्यात्, तस्य नकारस्य लोपः न भवेत् इति कृत्वा अर्थवत् इति विशेषणम् आवश्यकं वर्तते इति समाधानं वक्तुं शक्यते। एतादृशः विचारः कैयटेनापि कृतं वर्तते। अत्र प्रतिवर्णम् अत्र विभक्त्युत्पत्ति प्रसंगः न च प्रतिवर्णं धातु संज्ञा समावेशः अयं भावः अविशेषेण स्वादयः उत्पद्यन्ते तेषु उत्पन्नेषु अर्थनियमः प्रकृतार्थापेक्षा वा प्रत्ययनियमः स्यात् स्वादित्पत्तिः अव्ययादिव इति स्यात्। एवं संघातस्यैव ऐकार्थ्या स्वभावो वर्णात् इत्तद्वर्णानाम् अर्थवत्ता पक्षे तत्र हि तन्त्रेणैकैव विभक्ति समुदायार्थं गतमेकत्वं प्रत्यायिष्यति। एवं कश्चन विचारः वर्तते, किन्तु सः विचारः भूयान् वर्तते, तस्य विचारे एव अधिकः प्रयत्नः स्यात् इति कृत्वा सम्यक् विचारः तत्र न क्रियते अस्माभिः। अग्रे तत्र उच्यते अधातुरिति किमर्थम्? अधातुः इत्यस्य धातु भिन्नस्यैव प्रातिपदिकसंज्ञा भवति इति किमर्थम् उक्तं वर्तते? अत्र उच्यते अहन् वृत्तम् इति वाक्यं वर्तते। वृत्रम् अहन् मुखरूपेण एतत् वाक्यं वर्तते। अहन् वृत्रम् इति अत्र उक्तं वर्तते। अत्र हन धातोः लङ्लकारे तिप् प्रत्यये प्रथम पुरुषे एकवचने अडागमे सति अहनति इत्यवस्थायां ति घटकस्य इकारस्य लोपे तकारस्य हलङ्यादि लोपे अहन् इति यत् स्वरूपं वर्तते तद् धातुरूपं वर्तते। अत्र यद् अडागमः यदागमः तद्गुणीभूता तद्ग्रहणेन गृह्यते इति रीत्या अ इत्यपि धातु घटकमेव मत्वा अत्र अधातुः इत्यस्य विशेषणस्य अभावे अहन् इति समुदायस्य अत्र धातु संज्ञा स्यात्। न लोपः प्रातिपदिकान्तस्य इतने सूत्र नकारस्य लोपः स्यात्, तो अहवृत्रम् इति वाक्यं स्यात्, अहन् वृत्रम् इति वाक्यं न स्यात्। अतः अत्र अधातुः इति प्रतिषेधः अथवा तत्र विशेषणं शब्दस्वरूपस्य तत्र दत्तं वर्तते। एवमेव कैयटः अपि कथयति विहित विशेष विहितत्वात् लङ्गाद्युत्पत्तौ सति सत्यां लङ्गाद्युत्पत्तौ सत्याम् अडागमस्य धातुभक्तत्वात् प्रातिपदिकसंज्ञायां सत्यां न लोप प्रसंगः यथा पूर्वस्माभिः। अत्र कश्चन अन्यो विचारः गच्छति। भवतु नाम अधातु पदाभावात् अहन् इत्यस्य प्रातिपदिकसंज्ञा भविष्यति भवतः कथनं वर्तते, किन्तु प्रत्ययान्तत्तन्तु तु वर्तते एव अहन् इत्यत्र। तो प्रत्यांत भिन्नत्वाभावात् एतस्य प्रातिपदिकसंज्ञा न स्यात्। यतोहि प्रत्ययलक्षणेन अत्र प्रत्यांतत्वम् अत्र स्यादेव इति वक्तुं शक्यते।
तदा कैयटः समादधाति न संबुद्ध्योरिति ज्ञापनात् न लोपे विधीयमाने प्रत्यलक्षणेन अप्रत्यय इति निषेधाभावात् इति भाष्यतः समादधाति। इत्थं कश्चन विचारः पृथक्तया अत्र कैयटेन कृतः वर्तते। अग्रे पुनः अपि विचारः कश्चन आयाति। अधातुरिति शक्यम अवक्तुम्, अर्थात अधातु इति पदस्य आवश्यकता एव नास्ति। अर्थवद अधातुर प्रत्यय इत्यत्र अर्थवद प्रत्ययः प्रातिपदिकम् इत्येतावदेव सूत्रमस्ति। अधातु इति पदं मास्तु इत्यर्थः। प्रश्नः भवति तर्हि अहनवृत्रम् इत्यत्र अहनि इत्यत्र प्रातिपदिकसंज्ञायाः वारणं कथं स्यात्? तस्मान्न भवति अहनवृत्रम् इति। समाधानं वदति भाष्यकारः। आचार्यप्रवृत्तिर्ज्ञाप्यति न धातोः प्रातिपदिकसंज्ञा भवति यदयं सुपो धातु प्रातिपदिकयोर् धातुग्रहणं करोति। तो सुपो धातु प्रातिपदिकयोः इत्यत्र धातुग्रहणं कृतं वर्तते। चेत् धातोः प्रातिपदिकसंज्ञा स्यात् तो सुपः प्रातिपदिकस्य इत्येव सूत्रं स्यात्। यतो हि धातोः प्रातिपदिकसंज्ञायां जातायां प्रातिपदिकपदेन यथा प्रातिपदिकानां ग्रहणं तथैव धातूनामपि ग्रहणं स्यात्। तत्र धातुग्रहणस्तत्र आवश्यकता एव नास्ति, किन्तु सूत्रकारेण तत्र धातुग्रहणं कृतं वर्तते। अतः ज्ञायते प्रातिपदिकपदेन धातूनां ग्रहणं न भवितुमर्हति। फलतः धात्वयवस्य सुपः तत्र लोपापत्तिर्न स्यात्। तस्मात् धेतोः अत्र धातुग्रहणम् आवश्यकम्। अनेन ज्ञापनेन धातूनां स्वयमेव प्रातिपदिकसंज्ञायाः प्राप्तिः स्यात्। फलतः सूत्रे धातूनां प्रातिपदिकसंज्ञावारणाय तत्र आवश्यकं यदा नास्ति तर्हि अधातुग्रहणं कथं कृतं भगवता सूत्रकारेण? अतः अधातुग्रहणम् इति प्रत्याख्येयम्। भाष्यकारः पुनः कथयति नैतदस्ति ज्ञापकम्, एतद् ज्ञापकं नास्ति। प्रतिषिद्धार्थमेव एतत् स्यात्। अर्थात एतत् ज्ञापकं नास्ति, प्रतिषेधार्थमेव अत्र आवश्यकं वर्तते। कथम्? अपि काकः शेनायते, अपि काकः शेनायते, अत्र शेनायते इत्यत्र अत्र प्रातिपदिक संज्ञा शेनायते इत्यस्य न स्यात्। शेनाय इत्यस्य कथम्? अप्रत्ययः इति प्रतिषेधः स्यात् प्रातिपदिकसंज्ञा। धातुसंज्ञा मत्वैव तत्र धात्वैव सुपः लोपः भवति। अतः तदर्थं तत्र शेनायते प्रभृतिषु नाम धातुषु विषये तत्र सुपो धातु प्रातिपदिक सूत्रे धातुग्रहणम् आवश्यकं वर्तते। यदा धातुग्रहणम् आवश्यकं तेन धातुग्रहणेन तथा ज्ञापनं न कर्तुं शक्यते इति कृत्वा अधातुः इति यत् विशेषणम् अत्र दत्तं वर्तते तत् समीचीनमेव। इत्थं भगवता भाष्यकारेण अधातुग्रहणस्य प्रतिपादनं सम्यक्तया कृतम्। पुनः प्रश्नः भवति अप्रत्ययः इति किम्? अप्रत्ययः इति विशेषणस्य का आवश्यकता वर्तते? अप्रत्यय इति शक्यम् अवक्तुम्। अप्रत्यय इत्यस्य आवश्यकता एव नास्ति।
नहीं एवं सत् तत्र अप्रत्यय इति किं काण्डे कुड्ये काण्ड शब्दः कुड्य शब्दः तत्र काण्डे इति यद्रूपं सप्तम्यन्तं कुड्ये इति रूपं यत् सप्तम्यन्तम् अथवा यदा अत्र नपुंसकलिङ्गं काण्ड शब्दः कुण्ड शब्दः तदा प्रथमा द्विवचने द्वितीया द्विवचने काण्डे कुड्डे इति रूपम् अत्र अप्रत्ययः इति निषेधः न स्वीक्रियते तर्हि एतस्याः प्रातिपदिक संज्ञा स्यात् काण्डे इत्यस्य कुड्यस्य अत्र तदा ह्रस्वः स्यात् तर्हि काण्डि कुड्डि इति रूपं स्यात् काण्डे कुड्डि इति रूपं न स्यात् प्रश्नः भवति काण्डे कुड्डे इत्यत्रापि अत्र प्रत्यान्तत्वं तु नास्ति किन्तु काण्डे कुड्डे अत्र तत्र पूर्वद्भावेन अत्र प्रकृतित्वमेव तिष्ठेत् तर्हि कथं निषेधः तदा उच्यते परादिवद्भावेन प्रत्ययान्तत्वं परादिभावेन अत्र प्रत्ययान्तत्वं स्यात् एवं प्रत्ययान्तत्वमादाय एतस्य प्रातिपदिक संज्ञा न भवति अन्यथा अत्र प्रातिपदिक संज्ञां जातायां ह्रस्वे कृते सति काण्डि कुड्डि इति रूपं स्यात् फलतः अत्र अप्रत्यय इति तत्र विशेषणमपि आवश्यकं वर्तते भगवता भाष्यकारेण पुनः उच्यते अप्रत्यय इति शक्यम् अवक्तुम् अप्रत्ययम् इत्यस्यापि विशेषणस्य आवश्यकता नास्ति प्रश्नः भवति पुनः पुनः तत्र काण्डे कुड्डे एवं भूतानां प्रयोगाणां सिद्धिः कथं स्यात् तदा उच्यते कृत्तद्धितग्रहणं नियमार्थं भविष्यति कृत्तद्धितान्तस्यैव प्रत्ययान्तस्य प्रातिपदिक संज्ञा भवति नान्यस्य यतोहि अत्र कृत्पदं तद्धितपदं दत्तं वर्तते प्रत्ययग्रहणे तदादेतदन्तस्य ग्रहणमितिरीत्या कृतप्रत्ययान्तस्य तद्धितप्रत्ययान्तस्य समाससंज्ञकस्य शब्दस्य प्रातिपदिक संज्ञा भवति अत्र कृत्तद्धित प्रत्ययौ कथं गृहीतौ अन्ये प्रत्ययाः गृहीताः इति कृत्वा अत्र यत् कृत्पदं तद्धितपदमेव अत्र गृहीतं तेन ज्ञायते कृदन्तस्य तद्धितान्तस्य प्रातिपदिक संज्ञा भवति तद्भिन्नस्य प्रातिपदिक संज्ञा न भवति एतदर्थम् अत्र कृत्पदं तद्धितपदं दत्तं वर्तते फलतः अनयैव रीत्या अन्येषां प्रत्ययान्तानां प्रातिपदिक संज्ञायाः वारणं स्वयमेव स्यात् तद्वारणार्थम् अत्र अप्रत्ययः इति विशेषणम् आवश्यकं नास्ति फलतः प्रत्ययः इति विशेषणम् अत्र प्रत्याख्यातं प्रतीयते एवं रूपेण अप्रत्ययग्रहणस्य विषये प्रत्याख्यानं कदाचित् आयाति अत्रापि अन्यः तत्र विचारः आयाति यत्र समयः अपेक्षते इति कृत्वा अत्रैव विरम्यते श्वः एतस्मिन् विषये अपरोपि विचारः भविष्यति इत्येव अतः अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्